श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पूजिते त्वयि धर्मज्ञ पूजां प्राप्नोति मारुतः पूजिते त्वयि धर्मज्ञ पूजां प्राप्नोति मारुतः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जर पूजिते त्वयि धर्मज्ञ पूजां प्राप्नोति मारुतः। तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पर्वता पक्षिणो भवन् पूर्वं कृतयुगे तात पर्वता पक्षिणो भवन् तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पर्वता पक्षिणो भवन् तेऽभिजग्मुर्दिशः सर्वा गरुडानिलवेगिनः तेऽभिजग्मुर्दिशः सर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्घा सहर्षिभिः ततस्तेषु प्रयातेषु देवसङ्घा सहर्षिभिः तेऽपि जग्मुर्दिशः सर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्गा सहर्षिभिः भूतानि च भयं जग्मुः तेषां पतनशङ्कया भूतानि च भयं जग्मुः तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः भूतानि च वयं जग्मुः तेषां पतनशङ्कया ततः क्रुद्धसहस्राक्षः पर्वतानां शतक्रतुः पक्षां छिच्छेद वज्रेण तत्र तत्र सहस्रशः पक्षां छिच्छेद वज्रेण तत्र तत्र सहस्रशः समामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् समामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट् पक्षां छिच्छेद वज्रेण तत्र तत्र सहस्रशः समामुपगतः क्रुद्धो वज्रमुद्यम्य देवराट्
ततोऽहं सहसा क्षिप्तः ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना श्वसनेन महात्मना ततोऽहं सहसा क्षिप्तः ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना श्वसनेन महात्मना अस्मिन् लवणतो ये च अस्मिन् लवणतो ये च प्रक्षिप्तप्लवगोत्तम प्रक्षिप्तप्लवगोत्तम अस्मिन् लवणतो ये च अस्मिन् लवणतो ये च प्रक्षिप्तप्लवगोत्तम प्रक्षिप्तप्लवगोत्तम ततोऽहं सहसा क्षिप्तः श्वसनेन महात्मना अस्मिन् लवणतो ये च प्रक्षिप्तप्लवगोत्तम गुप्तपक्षसमग्रश्च गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः तव पित्राभिरक्षितः गुप्तपक्षसमग्रश्च गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः तव पित्राभिरक्षितः ततोऽहं मानयामि त्वाम् ततोऽहं मानयामि त्वाम् मान्यो हि मम मारुतः मान्यो हि मम मारुतः ततोऽहं मानयामि त्वाम् ततोऽहं मानयामि त्वाम् मान्यो हि मम मारुतः मान्यो हि मम मारुतः गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वाम् मान्यो हि मम मारुतः त्वया मे ह्येष सम्बन्धः त्वया मे ह्येष सम्बन्धः कपि मुख्यमहागुणः कपि मुख्यमहागुणः त्वया मे ह्येष सम्बन्धः त्वया मे ह्येष सम्बन्धः कपि मुख्यमहागुणः कपि मुख्यमहागुणः अस्मिन्नेवं गते कार्ये अस्मिन्नेवं गते कार्ये सागरस्य ममैव च सागरस्य ममैव च अस्मिन्नेवं गते कार्ये अस्मिन्नेवं गते कार्ये सागरस्य ममैव च सागरस्य ममैव च त्वया मे ह्येष सम्बन्धः कपि मुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमना कर्तुं प्रीतिं प्रीतमना कर्तुम् त्वमर्हसि महाकपे त्वमर्हसि महाकपे प्रीतिं प्रीतमना कर्तुं प्रीतिं प्रीतमना कर्तुम् त्वमर्हसि महाकपे त्वमर्हसि महाकपे श्रमं मोक्षय पूजां च श्रमं मोक्षय पूजां च गृहाण कपि सत्तम गृहाण कपि सत्तम श्रमं मोक्षय पूजां च श्रमं मोक्षय पूजां च गृहाण कपि सत्तम गृहाण कपि सत्तम प्रीतिं प्रीतमना कर्तुम् त्वमर्हसि महाकपे श्रमं मोक्षय पूजां च गृहाण कपि सत्तम प्रीतिं च बहुमन्यस्व प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् प्रीतोऽस्मि तव दर्शनात् प्रीतिं च बहुमन्यस्व प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपि श्रेष्ठः एवमुक्तः कपि श्रेष्ठः तं न गोत्तममब्रवीत् तं न गोत्तममब्रवीत् एकमुक्तः कपि श्रेष्ठः एवमुक्तः कपि श्रेष्ठः तं न गोत्तममब्रवीत् तं न गोत्तममब्रवीत् प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपि श्रेष्ठः तं न गोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यम् प्रीतोऽस्मि कृतमातिथ्यम् मन्युरेषोपनीयताम् मन्युरेषोपनीयताम् प्रीतोऽस्मि कृतमातिथ्यम् प्रीतोऽस्मि कृतमातिथ्यम् मन्योरेषोपनीयताम् मन्युरेषोपनीयताम्
प्रीतोऽस्मि कृतमातिथ्यम् प्रीतोऽस्मि कृतमातिथ्यम् मन्युरेषोपनीयताम् मन्युरेषोपनीयताम् त्वरते कार्यकालो मे त्वरते कार्यकालो मे यहश्च व्यतिवर्तते यहश्च व्यतिवर्तते त्वरते कार्यकालो मे त्वरते कार्यकालो मे ह्यश्च व्यतिवर्तते यहश्च व्यतिवर्तते प्रीतोऽस्मि कृतमादित्यम् मन्युरेषोपनीयताम् त्वरते कार्यकालो मे यहश्च व्यतिवर्तते प्रतिज्ञा च मया दत्ता प्रतिज्ञा च मया दत्ता न स्थातव्यम् इहान्तरा न स्थातव्यम् इहान्तरा प्रतिज्ञा च मया दत्ता प्रतिज्ञा च मया दत्ता न स्थातव्यम् इहान्तरा न स्थातव्यम् इहान्तरा इत्युक्त्वा पाणिना शैलम् इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः आलभ्य हरिपुङ्गवः इत्युक्त्वा पाणिना शैलम् इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः आलभ्य हरिपुङ्गवः प्रतिज्ञा च मया दत्ता न स्थातव्यम् इहान्तरा इत्युक्त्वा पाणिना शैलम् आलभ्य हरिपुङ्गवः जगामाकाशमाविश्य जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव वीर्यवान् प्रहसन्निव जगामाकाशमाविश्य जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्याम् सपर्वतसमुद्राभ्याम् बहुमानादवेक्षितः बहुमानादवेक्षितः सपर्वतसमुद्राभ्याम् सपर्वतसमुद्राभ्याम् बहुमानादवेक्षितः बहुमानादवेक्षितः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्याम् बहुमानादवेक्षितः पूजितश्चोपपन्नाभिः पूजितश्चोपपन्नाभिः आशीर्भिरनिलात्मजः आशीर्भिरनिलात्मजः पूजितश्चोपपन्नाभिः पूजितश्चोपपन्नाभिः आशीर्भिरनिलात्मजः आशीर्भिरनिलात्मजः अतोर्ध्वम् दूरमुत्पत्य अतोर्ध्वम् दूरमुत्पत्य हित्वा शैलमहार्णवो हित्वा शैलमहार्णवो अथोर्ध्वम् दूरमुत्पत्य अतोर्ध्वम् दूरमुत्पत्य हित्वा शैलमहार्णवो हित्वा शैलमहार्णवो पूजितश्चोपपन्नाभिः आशीर्भिरनिलात्मजः अतोर्ध्वम् दूरमुत्पत्य हित्वा शैलमहार्णवो पितुः पन्थानमास्थाय पितुः पन्थानमास्ताय जगाम विमलेम्बरे जगाम विमलेम्बरे पितुः पन्थानमास्थाय पितुः पन्थानमास्ताय जगाम विमलेम्बरे जगाम विमलेम्बरे ततश्चोर्ध्वगतिम् प्राप्य ततश्चोर्ध्वगतिम् प्राप्य गिरिम् तमवलोकयन् गिरिम् तमवलोकयन् ततश्चोर्ध्वगतिम् प्राप्य ततश्चोर्ध्वगतिम् प्राप्य गिरिम् तमवलोकयन् गिरिम् तमवलोकयन् पितुः पन्थानमास्ताय जगाम विमलेम्बरे ततश्चोर्ध्वगतिम् प्राप्य गिरिम् तमवलोकयन् वायुसूनुर्निरालम्बे वायुसूनुर्निरालम्बे जगाम विमलेम्बरे जगाम विमलेम्बरे वायुसूनुर्निरालम्बे वायुसूनुर्निरालम्बे जगाम विमलेम्बरे जगाम विमलेम्बरे तद्वितीयम् हनुमतः तद्वितीयम् हनुमतः दृष्ट्वा कर्म सुदुष्करम् दृष्ट्वा कर्म सुदुष्करम् तद्वितीयम् हनुमतः तद्वितीयम् हनुमतः दृष्ट्वा कर्म सुदुष्करम् दृष्ट्वा कर्म सुदुष्करम् वायुसूनुर्निरालम्बे जगाम विमलेम्बरे तद्वितीयम् हनुमतः
दृष्ट्वा कर्मसु दुष्करम् प्रशशंसुः सर्वे प्रशशंसुसुरा सर्वे सिद्धाश्च परमर्षयः सिद्धाश्च परमर्षयः प्रशशंसुः सर्वे प्रशशंसुसुरा सर्वे सिद्धाश्च परमर्षयः सिद्धाश्च परमर्षयः देवताश्च भवन् हृष्टाः देवताश्च भवन् हृष्टाः तत्रस्थास्तस्य कर्मणा तत्रस्थास्तस्य कर्मणा देवताश्च भवन् हृष्टाः देवताश्च भवन् हृष्टाः तत्रस्थास्तस्य कर्मणा तत्रस्थास्तस्य कर्मणा प्रशंसुसुरा सर्वे सिद्धाश्च परमर्षयः देवताश्च भवन् हृष्टाः तत्रस्थास्तस्य कर्मणा काञ्चनस्य सुनाभस्य काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः सहस्राक्षश्च वासवः काञ्चनस्य सुनाभस्य काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः सहस्राक्षश्च वासवः उवाच वचनं श्रीमान् उवाच वचनं श्रीमान् परितोषात् सगद्गदम् परितोषात् सगद्गदम् उवाच वचनं श्रीमान् उवाच वचनं श्रीमान् परितोषात् सगद्गदम् परितोषात् सगद्गदम् काञ्चनस्य सुनाभस्य सहस्राक्षश्च वासवः उवाच वचनं श्रीमान् परितोषात् सगद्गदम् सुनाभं पर्वतश्रेष्ठम् सुनाभम् पर्वतश्रेष्ठम् स्वयमेव शचीपतिः स्वयमेव शचीपतिः सुनाभं पर्वतश्रेष्ठम् सुनाभम् पर्वतश्रेष्ठम् स्वयमेव शचीपतिः स्वयमेव शचीपतिः हिरण्यनाभः शैलेन्द्र हिरण्यनाभः शैलेन्द्र परितुष्टोऽस्मि ते भृशम् परितुष्टोऽस्मि ते वृषम् हिरण्यनाभः शैलेन्द्र हिरण्यनाभः शैलेन्द्र परितुष्टोऽस्मि ते भृशम् परितुष्टोऽस्मि ते वृषम् सुनाभम् पर्वतश्रेष्ठम् स्वयमेव शचीपतिः हिरण्यनाभः शैलेन्द्र परितुष्टोऽस्मि ते वृषम् अभयं ते प्रयच्छामि अभयम् ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम् तिष्ठ सौम्य यथा सुखम् अभयं ते प्रयच्छामि अभयम् ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम् तिष्ठ सौम्य यथा सुखम् साह्यं कृतं त्वया सौम्य साह्यम् कृतम् त्वया सौम्य विक्रान्तस्य हनूमतः विक्रान्तस्य हनूमतः साह्यं कृतं त्वया सौम्य साह्यम् कृतम् त्वया सौम्य विक्रान्तस्य हनूमतः विक्रान्तस्य हनूमतः अभयम् ते प्रयच्छामि तिष्ठ सौम्य यथा सुखम् साह्यम् कृतम् त्वया सौम्य विक्रान्तस्य हनूमतः क्रमतो योजनशतम् क्रमतो योजनशतम् निर्भयस्य भये सति निर्भयस्य भये सति क्रमतो योजनशतम् क्रमतो योजनशतम् निर्भयस्य भये सति निर्भयस्य भये सति रामस्यैष हितायैव रामस्यैष हितायैव याति दाशरथेर्हरिः याति दाशरथेर्हरिः रामस्यैष हितायैव रामस्यैष हितायैव याति दाशरथेर्हरिः याति दाशरथेर्हरिः क्रमतो योजनशतम् निर्भयस्य भये सति रामस्यैष हितायैव याति दाशरथेर्हरिः सत्क्रियां कुर्वता तस्य सत्क्रियाम् कुर्वता तस्य तोषितोऽस्मि भृशं त्वया तोषितोऽस्मि वृषम् त्वया सत्क्रियां कुर्वता तस्य सत्क्रियाम् कुर्वता तस्य तोषितोऽस्मि भृशं त्वया तोषितोऽस्मि वृषम् त्वया ततः प्रहर्षम् अगमद् ततः प्रहर्षम् अगमद्
विपुलं पर्वतोत्तमः विपुलं पर्वतोत्तमः ततः प्रहर्षम् अगमद् विपुलं पर्वतोत्तमः विपुलं पर्वतोत्तमः सत्क्रियां कुर्वता तस्य तोषितोऽस्मि वृषं त्वया ततः प्रहर्षम् अगमद् विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुम् देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुम् स वै दत्तवरशैलो बभूवावस्थितस्तदा स वै दत्तवरशैलो बभूवावस्थितस्तदा देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुम् स वै दत्तवरशैलो बभूवावस्थितस्तदा हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरम् हनूमांश्च मुहूर्तेन व्यतिचक्रामसागरम् ततो देवास गन्धर्वाः सिद्धाश्च परमर्षयः ततो देवास गन्धर्वाः सिद्धाश्च परमर्षयः हनुमांश मुहूर्तेन व्यतिचक्रामसागरम् ततो देवास गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवन् सूर्यसङ्काशाम् सुरसां नागमातरम् अब्रुवन् सूर्यसङ्काशाम् सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि अयं वातात्मजः श्रीमान् प्लवते सागरोपरि अब्रुवन् सूर्यसङ्काशां सुरसां नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनुमान् नाम तस्य त्वम् मुहूर्तं विघ्नमाचर हनुमान् नाम तस्य त्वम् मुहूर्तं विघ्नमाचर राक्षसं रूपमास्थाय सुघोरं पर्वतोपमम् राक्षसं रूपमास्थाय सुघोरं पर्वतोपमम् हनुमान् नाम तस्य त्वम् मुहूर्तं विघ्नमाचर राक्षसं रूपमास्ताय सुघोरं पर्वतोपमम् दंश्राकराळं पिङ्गाक्षम् वक्त्रं कृत्वा नभस्पृशम् दंश्राकराळं पिङ्गाक्षम् वक्त्रं कृत्वा नभस्पृशम् बलमिच्छामहे ज्ञातुम् भूयश्चास्य पराक्रमम् बलमिच्छामहे ज्ञातुम् भूयश्चास्य पराक्रमम् दंश्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्पृशम् बलमिच्छामहे ज्ञातुम्
भूयश्चास्य पराक्रमम् त्वां विजेष्यत्युपायेन त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति विषादं वा गमिष्यति त्वां विजेष्यत्युपायेन त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति विषादं वा गमिष्यति एवमुक्ता तु सा देवी एवमुक्ता सा देवी दैवतैरभिसत्कृता दैवतैरभिसत्कृता एवमुक्ता तु सा देवी एवमुक्ता सा देवी दैवतैरभिसत्कृता दैवतैरभिसत्कृता त्वां विजेष्यत्युपायेन विषादं वा गमिष्यति एवमुक्ता तु सा देवी दैवतैरभिसत्कृता समुद्रमध्ये सुरसा समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः बिभ्रति राक्षसं वपुः समुद्रमध्ये सुरसा समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः बिभ्रति राक्षसं वपुः विकृतं च विरूपं च विकृतं च विरूपं च सर्वस्य च भयावहम् सर्वस्य च भयावहम् विकृतं च विरूपं च विकृतं च विरूपं च सर्वस्य च भयावहम् सर्वस्य च भयावहम् समुद्रमध्ये सुरसा बिभ्रति राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहम् प्लवमानं हनूमन्तं प्लवमानं हनूमन्तम् आवृत्येदमुवाचः आवृत्येदमुवाचः प्लवमानं हनूमन्तं प्लवमानं हनूमन्तम् आवृत्येदमुवाचः आवृत्येदमुवाचः मम भक्षप्रदिष्टस्त्वं मम भक्षप्रदिष्टस्त्वम् ईश्वरैर्वानरर्षभ ईश्वरैर्वानरर्षभ मम भक्षप्रदिष्टस्त्वं मम भक्षप्रदिष्टस्त्वम् ईश्वरैर्वानरर्षभ ईश्वरैर्वानरर्षभ प्लवमानं हनूमन्तम् आवृत्येदमुवाचः मम भक्षप्रदिष्टस्त्वम् ईश्वरैर्वानरर्षभ